ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुस्सप्ततितमः पाठः गतपाठः प्रवृत्तः। चतुस्सप्ततितमस्य पाठस्य अस्य आरम्भे तावत् अस्माभिः दोष इति षकारान्तशब्दविषये विशेषः पठितः। तत्र दोः इति रूपं यद्यपि अस्माभिः विगतपाठे एव साधितं प्रथमाविभक्तेः एकवचने, परन्तु तत्र दोषौ दोषः दोषं दोषौ इमानि सुटि रूपाणि, किञ्च शसादौ तत्र कश्चन विशेषः दृष्टः पद्दन्नोमासिति इत्यादि सूत्रं यत् पूर्वं पठितं तस्य अत्र दोषन्नादेशार्थं प्रवृत्तिः भवति इति च पठितं। तत्र दोषन्नादेशपक्षे दोषणः इत्यपि रूपम् इत्यादीनि अपि रूपाणि भवन्ति। दोषणः दोषण दोषः दोषा इत्यादीनि सर्वाणि अपि रूपाणि तत्र अस्माभिः साधितानि। तदनन्तरम् अग्रिमः तत्र षकारान्तः शब्दः दृष्टः विष इति, तस्य मूले एव व्युत्पादनम् अपि उक्तं। विषप्रवेशने सन्नन्तात् क्विप् कत्वस्य असिद्धत्वात् संयोगान्तलोपः तत्र भवति। व्रश्च इत्यनेन तत्र षत्वं भवति। चष्ट्वचर्त्वे सति तत्र विविड् इति रूपद्वयं लभ्यते। ततश्च विविक्षौ विविक्षः इत्यादीनि अन्यानि अपि रूपाणि अस्माभिः तत्र साधितानि। तदनन्तरं तक्षु इत्यस्मात् धातोः गो इति उपपदे सति रक्ष इत्यस्माच्च धातोः तत्र तक्ष इति षकारान्तं रूपं, गोरक्ष इति च षकारान्तं रूपं। रूपं नाम शब्दरूपम् इति भावः भवति। एतत् शब्दद्वयस्य च अस्माभिः तट् तड् रक्षौ तट् तड् तक्षौ तक्षः इत्यादीनि, किञ्च गोरड् गोरड् गोरक्षौ गोरक्षः इत्यादीनि च रूपाणि तत्र साधितानि। ततः ण्यन्तात् क्विपि सति अपि कश्चन विशेषः अत्र दृष्टः। तत्र उक्तं मूले तक्षिरक्षिभ्यां ण्यन्ताभ्यां क्विपि तु स्कोः संयोगाद्योरन्ते च इति न प्रवर्तते, नाम अस्य प्रवृत्तिः न भवति। कुतः? तत्रोक्तं णिलोपस्य स्थानिवद्भावात् इति। नाम णिलोपः यः भवति सः स्थानिवद्भावं प्राप्य तत्र लभ्यते, एवं खलु। किञ्च तत्र स्थानिवद्भावस्य निषेधः पूर्वत्रासिद्धेन स्थानिवत् इत्यनेन भवति इति तु नास्ति। कुतः नास्ति इति चेत् तस्य दोषः संयोगादिलोपलत्वणत्वेषु इति तत्र संयोगादिलोपे कर्तव्ये पूर्वत्रासिद्धेन स्थानिवत् इति न प्रवर्तते इति पूर्वम् अस्माभिः पठितं वर्तते। सा व्यवस्था अत्र ग्रन्थकारेण स्मारिता तावदेव। तस्मात् संयोगान्तलोपः एव। अतः तादृश अवस्थायां तक् तग् गोरक् गोरग् इत्यादीनि रूपाणि भवन्ति इति मूले अस्माभिः दृष्टम्।
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं लक्षिताः। णिलोपस्येति णेरनिटि इति णिलोपस्य अचः परस्मिन् इति स्थानिवत्वादित्यर्थः। तस्य दोष इति तस्मादिति स्कोः इत्यस्य प्रवृत्तेरित्यर्थः। सति च षकारस्य संयोगान्तलोपे ककारस्य जष्ट्वचर्त्वे इत्यभिप्रेत्य आह तक् तग् गोरक् गोरग् इति इत्यादीनि सर्वाणि अपि रूपाणि तत्र अस्माभिः साधितानि। अधुना तावत् षकारान्तेषु शब्देषु अग्रे प्रायः अन्तिमः शब्दः पठनीयः वर्तते षकारान्तेषु ग्रन्थक्रमानुसारेण। एतावान् विशेषाः गते पाठे 74तमे पाठे प्रवृत्तः। अधुना तावत् अस्माकं क्रमे 75तमः एषः पाठः हलन्तपुल्लिङ्गप्रकरणस्यास्य आरब्धो भवति। तत्र कथयति अग्रे किं कथयन्नस्ति व्याख्याता इति पश्यामः। कथयति डुपच्चष्पाके नाम अग्रिमशब्दस्य तत्र व्युत्पत्तिः या मूले उक्ता वर्तते तां व्युत्पत्तिं पुरस्कृत्य प्रस्तौति। नाम तत्र मूलतः विमर्शं करोति। डुपचष् पाके अस्मात् सनि नाम सन् प्रत्ययः क्रियते। केन? तदेव धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रम् अग्रे पठिष्यते तेन। डुपचष् पाके अस्मात् सनि सन्यङोः इति द्वित्वं नाम सनि परतः सन्यङोः इत्यनेन द्वित्वं क्रियते। पच पच स एवं किल? कथयति हलादिशेषः नाम अभ्यासस्य आदिहल् शिष्यते अन्यहलो लुप्यन्ते। तत्र पपच स सम्यक्। ततश्च कथयति सन्यतः इति अभ्यास अकारस्य इत्त्वं नाम अभ्यासाकारस्य नाम अभ्यासस्य यः अकारः तस्य इत्त्वम्। अभ्यासश्च पूर्वोऽभ्यासः नाम द्वित्वे पूर्वखण्डः यः भवति सः अभ्यासः इति अग्रे पठिष्यते। सम्यक्। तर्हि अभ्यासः कः अस्ति? प अस्ति। तस्य यः अकारः तस्य इत्त्वं पि पच् स। कथयति चोः कुः इति चकारस्य कुत्वम् एवं खलु? नाम पच् इत्यत्र यः चकारः तस्य स्थाने ककारः आगच्छति। पि पक् स। सम्यक्। अग्रे प्रत्ययावयवत्वात् सस्यशः नाम सनः स अस्ति। सन् इति प्रत्ययः वर्तते। तस्य सकारः अस्य प्रत्ययस्य अवयवभूतः वर्तते। अतः किञ्च कवर्गात् परतः अपि वर्तते। अतः आदेशप्रत्यययोः इत्यनेन सूत्रेण तत्र सकारस्य षत्वं भवति। अतः पिपक्ष पिपक्ष इति रूपं सिद्धं भवति। एवं खलु? अतो लोपः इत्यनेन षकारोत्तरवर्तिनः अकारस्य लोपः वक्तव्यः। परन्तु ततः पूर्वं क्विप् प्रत्ययः अपि कर्तव्यः। सन्नन्तात् क्विप् प्रत्ययः नाम सन्नन्तस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा उच्यते खलु। अतः तद्धातुत्वमादाय तस्मात् क्विप् प्रत्ययः वक्तव्यः। ततः अतो लोपः इत्यनेन अकारस्य लोपः। अकारस्य लोपे सति पिपक्ष इति षकारान्तः शब्दः लभ्यते। सम्यक्। कथयति अग्रे ततः सोर्लोपे नाम
सुप्रत्ययः क्रियते प्रातिपदिकात् सुबुत्पत्तिः भवति पिपक्ष सु सोर्लोपे नाम सु इत्यस्य लोपः भवति लोपे सति कथयति स्कोः संयोगाद्योरन्ते च इति ककारस्य लोपमाशङ्क्य आह नाम पिपक्ष इत्यत्र यः ककारः वर्तते तस्य ककारस्य लोपः स्कोः संयोगाद्योरन्ते च इत्यनेन स्यात् इति शङ्कां पुरस्कृत्य आह कुत्वस्य असिद्धत्वादिति मूले पश्यन्तु उक्तं खलु स्कोः इति कलोपं प्रति स्कोः संयोगाद्योरन्ते च इत्यनेन ककारस्य यः लोपः प्राप्यमाणः वर्तते तं प्रति अथवा यः कलोपः उच्यते स्कोः संयोगाद्योरन्ते च इत्यनेन कुत्वस्य असिद्धत्वात् संयोगान्तलोपः नाम कुत्वं यद्वर्तते तद् असिद्धं वर्तते एवं किल नाम पिपक्ष इत्यत्र यः ककारः आगतः सः कस्य विधानद्वारा आगतः इति चेत् चोः कुः इति सूत्रविधानद्वारा सः अत्र लब्धः एवं किल चोः कुः इति तु स्कोः संयोगाद्योरन्ते च इत्यस्य दृष्ट्या नास्ति एव नास्ति यदि कुतः नास्ति असिद्धत्वात् नास्ति चेत् तर्हि चोः कुः इत्यनेन यत् कुत्वं क्रियते तत् कुत्वमपि एतत् सूत्रदृष्ट्या नास्ति एतत् सूत्रदृष्ट्या नाम स्कोः संयोगाद्योरन्ते च इति सूत्रदृष्ट्या नास्ति सम्यक् अतः तत्र यदि ककारः एव नास्ति तर्हि लोपः कस्य कर्तव्यः चकारस्य तु लोपः स्कोः संयोगाद्योरन्ते च इत्यनेन कर्तुं नैव शक्यः वा न अतः प्रकृते स्कोः संयोगाद्योरन्ते च इत्यस्य प्रवृत्तिरेव न भवति व्याख्याता कथयति चकारस्थानिकस्य इति शेषः इति तत्र नाम चकारः स्थानी वर्तते यस्य ककारस्य एवं खलु तस्य ककारस्य असिद्धत्वं वर्तते अतः स्कोः संयोगाद्योरन्ते च इति नैव प्रवर्तते इति भावः यद् मूले उक्तं तस्याः पङ्क्तेः कुत्वस्य असिद्धत्वात् संयोगान्तलोपः नाम संयोगान्तलोपः एव भवति तर्हि किं पिपक् इति अवशिष्यते व्याख्याता कथयति सति च षकारस्य संयोगान्तलोपे नाम संयोगान्तलोपः भवति झल्परत्वनिवृत्त्या नाम झल्परकत्वं न लभ्यते यदा षकारस्य लोपः भवति पूर्वप्रवृत्तककारस्य निवृत्तौ नाम पूर्वप्रवृत्तककारः नाम कः चोः कुः इत्यनेन प्रवर्तते यः ककारः निवृत्तौ पदान्तत्वात् कुत्वे नाम पुनः पदान्तत्वात् कुत्वं तत्र भवति झलपरकत्वमाश्रित्य यत् कुत्वं प्राप्तं तत्तु निवर्तते परन्तु पदान्तत्वमाश्रित्य कुत्वं तु निर्बाधं पदान्तत्वमाश्रित्य कुत्वस्य तु तत्र प्रवृत्तिः भवत्येव वा न वा अतः तत्र नाम तेनैव केन सूत्रेण चोः कुः इत्यनेन तस्य निमित्तद्वयमस्ति खलु झलि अथवा पदान्ते इति खलु उच्यते चवर्गस्य कवर्गादेशः झलि पदान्ते इति खलु उच्यते अतः अस्तु षकारः झल्रूपः गतः संयोगान्तलोपः इत्यनेन गतः यदि संयोगान्तलोपत्वेन यदि गतः तर्हि पदान्ते तु लभ्यते एव खलु चकारः नाम निमित्तापाये नैमित्तिकस्याप्यपायः नाम षकारः परतः झल्रूपः नास्ति तर्हि चोः कुः इत्यनेन पिपच् इत्यत्र चकारस्य ककारादेशः भवितुं नार्हति इति चेत् चिन्ता नास्ति पदस्य अन्ते तु अस्ति खलु षकारस्य लोपानन्तरं पदस्य अन्ते अस्ति इति कृत्वा पदान्तत्वात् तत्र चोः कुः प्रवर्तते एव अतः पिपक् इत्येव आयाति आहत्य नाम
अन्ततः पिपक् इत्येव लभ्यते इति भावः। कथयति इति अभिप्रेत्य आहा इति एवम् अभिप्रेत्य कथयति। किं कथयति? पिपक् पिपगिति मूले द्रष्टव्यं। रूपद्वयं प्रदत्तं वर्तते। पिपक् पिपग् इत्येवं रीत्या। नाम पिपक् इत्यवस्थायां झलाञ्जषोन्त इत्यनेन जष्त्वं भवति, पुनः वावसाने इत्यनेन चर्त्वं भवति इति भावः। एवं किल। अग्रे कथयति व्याख्याता पिपक्षौ पिपक्षः इत्यादि। नाम पक्तुम् इच्छति यः सः पिपक्। यतो हि पचधातोः सन्नन्तात् इदं सर्वं साधितं। तर्हि प्रथमायां विभक्तौ तत्र कथं रूपाणि? पिपक् पिपग् पिपक्षौ पिपक्षः। संबोधने हे पिपक् हे पिपग्, हे पिपक्षौ हे पिपक्षः। द्वितीय पिपक्षं पिपक्षौ पिपक्षः। तृतीय पिपक्षा पिपग्भ्यां पिपग्भिः। एवं खलु। भ्यामि परतः पिपदान्तत्वं लभ्यते। अतः तत्र संयोगान्तलोपः किञ्च चोःकुः इति च संयोगान्तलोपः चोःकुः जष्त्वञ्च इति इमानि कार्याणि तत्र अपि द्रष्टव्यानि। चतुर्थी पिपक्षे पिपग्भ्यां पिपग्भिः। पंचमी पिपक्षः पिपग्भ्यां पिपग्भ्यः। षष्ठी पिपक्षः पिपक्षोः पिपक्षां। सप्तमी पिपक्षि पिपक्षोः पिपक्षु इत्येवं रीत्या अत्र रूपाणि ज्ञेयानि। अग्रे कथयति व्याख्याता इङ्गितं करोति मूलं प्रति एवं विवगिति। तत्र उक्तं किल मूले एवं विवक् इति। तत्र वक्तुम् इच्छति विग्रहे वचपरिभाषणे इत्यस्मात् विवक्ष शब्दः पिपक्ष शब्दवदित्यर्थः। एवं खलु। कथं? वच् सन् वच् वच् सन् वच् सन् सन्यतः विवच् सन्। यथा पचधातोः विषये प्रक्रिया दृष्टा, सर्वापि प्रक्रिया अत्रापि तथैव वर्तते। भेदो नास्ति, व्यत्यासो नास्ति। विवक्ष नाम तद् क्विपि अलोपः तस्माच्च विवक्ष इत्यस्मात् सुप्रत्ययः हर्याजनसोर्लोपः संयोगान्तस्य लोपः इत्यनेन षकारस्य लोपः पिपक् जष्त्वं पिपग् विकल्पेन चर्त्वं क्षन्तव्यः विवग् पिपक् इति न विवग् विकल्पेन चर्त्वं विवग् विवग् इति रूपद्वयं लभ्यते। सम्यक्। तर्हि विवक् विवग् विवक्षौ विवक्षः। संबोधनं हे विवक् हे विवक् हे विवग् हे विवक्षौ हे विवक्षः। एवं खलु। ततश्च द्वितीया विवक्षं विवक्षौ विवक्षः। तृतीया विवक्षा विवग्भ्यां विवग्भिः। चतुर्थी विवक्षे विवग्भ्यां विवग्भ्यः। पंचमी विवक्षः विवग्भ्यां विवग्भ्यः। षष्ठी विवक्षः विवक्षोः विवक्षां। सप्तमी विवक्षि विवक्षोः विवक्षु। एवं खलु। एवं रीत्या अस्य रूपाणि। अग्रे व्याख्याता कथयति दिधगिति। मूले उक्तं खलु। किं पश्यन्तु। दिधक् कोऽर्थः? कथम् अस्य सिद्धिः इति चेत् कथयति व्याख्याता दग्धुम् इच्छति इत्यर्थे दाहभस्मीकरणे इति कथयति। कः धातुः? दहभस्मीकरणे कथयति इत्यस्मात् सनि अर्थात् दः सन् द्वित्वे केन सन्यङोः इत्यनेन दः दः सन् हलादिशेषः दः सन् अभ्यासस्य एत्वे। एवं खलु। तत्र प्रकृते अभ्यासरूपः
अभ्यासरूपः कः अवशिष्यते? द। अभ्यासस्य एत्वे इति न, अभ्यासस्य इत्वे, क्षन्तव्य, अभ्यासेत्वे इत्युक्तवान्, न तु अभ्यासस्य एत्वे, मया एव अशुद्धं पठितम्। अभ्यासेत्वे नाम अभ्यासस्य इत्वे, अभ्यासेत्वे नाम अभ्यासस्य इत्वं भवति, नाम पूर्वदैवकेन संज्ञतः इत्यनेन। अतः दि दः स इति स्थितिः जायते, तदेव व्याख्याता कथयन् अस्ति। दि दः स इति स्थिते अग्रे सूत्रमुच्यते दादेर्धातोर्घः नाम पूर्वं पठितं सूत्रमुच्यते। कथयति इति हस्य घत्वे, एवं खलु का स्थितिः जाता? दि दघ् स, स नाम कुतः आगतः? सनः स, ततः उत्तरवर्तीयः ककारः, ततः उत्तरवर्तीयः अकारः तस्य अधोलोपः इत्यनेन लोपः, सु इत्यस्य च हल्ङ्यादिन लोपः अत्र कृतः वर्तते इति भावः। सम्यक्। कथयति हस्य घत्वे दि दघ् स इति खलु स्थितिः लब्धा। कथयति एकाचो वशो भश् झषन्तस्य तत्फो झषन्तस्य स्थोः इति दकारस्य धत्वे, एवं खलु? दकारस्य धत्वे नाम दि दघ् स इत्यत्र द्वितीयः यः द इति दकारः वर्तते तस्य धत्वं भवति, दि धघ् स इति लभ्यते। तदेव कथयन् अस्ति स्थितिं दि धघ् स इति घकारस्य चर्त्वेन ककारे, केन? खरिच, खरिपरे झलाञ्चरः स्युः, एवं खलु? एवं किल? ततः चर्त्वेन ककारे का स्थितिः लब्धा? दि धक् स प्रत्ययावयवत्वात् सस्य षत्वे, सनः यः सकारः वर्तते तस्य षत्वं दि धक्ष, ततः क्विपि, अयं क्विपम् अधुना कुर्वन् अस्ति। नाम एतावता इतः प्राक् तनी स्थितिः एव एतेन उच्यमाना आसीत्। कर्तरि क्विप् दिधक्ष, दिधक्ष क्विप्, एवं खलु? दिधक्ष क्विप् अतोलोपे, आम्, अतोलोपमपि अधुना कुर्वन् अस्ति। अधुना कुर्वन् अस्ति चेत् तर्हि उपरि पश्यन्तु, दग्धुमिच्छति इत्यर्थे दः भस्मीकरणे इत्यस्मात् सनि द्वित्वे हलादिशेषे अभ्याससे एत्वे दिदः स् इत्यत्र स्, सनः स् हलरूपः न वक्तव्यः, सः पूर्णतया एव तत्र वक्तव्यः, एवं खलु? यतोहि अलोपादिकं सर्वं पश्चात् खलु कथयन् अस्ति, अतः इदं परिष्करणीयम्, एवं किल? यतोहि क्विपम् अल्लोपं च पश्चात् दर्शयन् अस्ति, अतः पूर्वं किमर्थं सनः सकारं हल्रूपं दर्शयति? अथवा लेखनदोषः सः? न, लेखनदोषः एव सः सम्पादकेन परिष्करणीयः। अस्तु, अथवा मूले एव तथा अस्ति तर्हि तु निश्चयेन सः दोषः अस्माभिः परिष्करणीयः। अस्तु, कथयति क्विपि अतौ लोपे नाम तत्र विद्यमानः यः अ तस्य लोपः भवति, दिधक्ष इति रूपं, दिधक्ष इति षकारान्तः शब्दः तत्र सिद्धः भवति। कथयति तस्मात् सुबुत्पत्तौ, अधुना सुबुत्पत्तिः भविष्यति, दिधक्ष सुप्रत्ययः सोर्लोपे नाम सोर्लोपः हल्ङ्यादिना सोर्लोपः भवति इति भावः, एवं किल? दिधक्ष स इत्यवस्थायां सु इत्यस्य स इति भवति, तस्यापि लोपः जातः, दिधक्ष इत्येव लभ्यते। कथयति चर्त्वस्य असिद्धत्वात्, एवं किल? तत्र घकारस्य चर्त्वेन ककारः विहितः खलु, दि ध घ स इत्यवस्थायां खरिवरझलाञ्चरः स्युः, अतः स्कोः संयोगाद्योरन्ते च इत्यस्य दृष्टौ तत्र नाम तच्चर्त्वम् असिद्धं वर्तते, तस्य दृष्टौ तत्र घकारः एव वर्तते इति भावः, एवं खलु? एवं किल? अतः कथयति ककारस्य निवृत्तौ पदान्तत्वात् जस्तु चर्त्वे इति भावः इति, नाम ककारस्य प्रवृत्तककारस्य निवृत्तौ नाम ककारस्य निवृत्तिः तत्र भवति इति भावः।
पदान्तत्वात् नाम तर्हि अत्र इदमपि वक्तव्यं पदान्तत्वात् नाम पदान्तत्वात् संयोगान्तस्य लोपः इत्यनेन षकारस्य लोपः भवति प्रथमाविभक्तेः एकवचने इति भावः। तदनन्तरं जष्ट्वं चर्त्वं च जष्ट्वेन दिधग् इति लभ्यते। वावसाने इत्यनेन विकल्पचर्त्वं पुरस्कृत्य दिधग् इति रूपद्वयं लभ्यते इति भावः। अग्रे कथयति दिधक्षौ दिधक्षः इत्यादि। नाम यथा पूर्वं रूपाणि साधितानि तद्वदेव इमानि, परन्तु मूलतः यः षकारान्तः शब्दः दः धातोः अत्र लब्धः तत्र प्रक्रियायां कश्चन विशेषः तावदेव। सम्यक्। अतः दिधक् दिधग् दिधक्षौ दिधक्षः इति प्रथमं, हे दिधक् हे दिधग् हे दिधक्षौ हे दिधक्षः इति सम्बोधन प्रथम, दिधक्षं दिधक्षौ दिधक्षः इति द्वितीय, दिधक्षा दिधग्भ्यां दिधग्भिः इति तृतीय, दिधक्षे दिधग्भ्यां दिधग्भ्यः इति चतुर्थी, दिधक्षः दिधग्भ्यां दिधग्भ्यः इति पञ्चमी, दिधक्षः दिधक्षोः दिधक्षु क्षन्तव्यः दिधक्षः दिधक्षोः दिधक्षाम् इति षष्ठी, दिधक्षि दिधक्षोः दिधक्षु इति च सप्तमी विभक्तिः भवति। सम्यक्। अयं वस्तुतः अन्तिमः शब्दः। मया पूर्वं विपक्ष इति उक्तं तथा न, परन्तु दिधक्ष इति अन्तिमः षकारान्तत्वेन शब्दः अत्र परिगणितः। यद्यपि अन्येपि भवितुम् अर्हन्ति, अन्ये यदि भवितुम् अर्हन्ति तर्हि तेषां प्रक्रियासिद्धान्तः अथवा प्रक्रियाक्रमः एवमेव भवति। कश्चन एव व्यत्यासः क्वचित् स्यात्। षकारान्तः चेत् शब्दः सम्पन्नः, तदनन्तरं तु प्रक्रिया एवमेव भवति। रूपाणि च प्रायशः इत्थमेव श्रूयन्ते षकारान्तेषु शब्देषु। व्याख्याता कथयति इति शान्ताः, मूले अपि दृश्यते इति शान्ताः नाम षकारान्ताः शब्दाः एते सम्पन्नाः अभूवन् इति भावः। समीचीनं। ततः अग्रे कथयति अथ सकारान्ताः निरूप्यन्ते इति। कपय् शषसर् हल् एवं खलु। तर्हि शषस वर्णक्रमे नाम प्रत्याहारवर्णक्रमे सकारः अग्रिमः वर्तते। तद्विषये अधुना चर्चा क्रियते। नाम सकारान्तः शब्दाः इदानीं साध्यन्ते। तत्र कथयति सुपीरिति एवं खलु। मूले तत्र उक्तं किल पिसगतौ सुष्ठु पेसति सुपीः सुपिसौ सुपिसः। पिस् गतौ इति धातोः क्विप् भवति। सु इति उपपदे सति सु पिस् क्विप्, क्विपः सर्वलोपो भवति। एवं खलु। प्रातिपदिकत्वं सम्पद्यते, सुत्पत्तिः जायते। एवं खलु। सु पिस् सु हल्ङ्यादिना सोर्लोपः भवति। व्याख्याता स्मारयति र्वोरुपधाया दीर्घ इकः इति दीर्घः सुप्रत्यये परतः। तत्र र्वोरुपधायाः दीर्घ इकः न सु इत्यस्य हल्ङ्यादिना लोपः भवति। तदनन्तरं सुपिस् इत्यत्र यः सकारः वर्तते तस्य सकारस्य तत्र रुत्वं ससजुषो रुः सुपिर्। इदानीं रेफान्तत्वमस्य लब्धम्। इक् च अत्र
र्वोरुपधः भूतः लभ्यते। र्वोरुपधायः नाम अन्त्यः वर्णः यः रेपः तस्मात् पूर्वम् उपधः भूतः यः इक् वर्तते तस्य दीर्घो भवति। सम्यक् नाम रोरुपधाया दीर्घ इकः इत्यस्य यानि निमित्तानि अपेक्षितानि तानि निमित्तानि अत्र उपलब्धानि भवन्ति। अतः दीर्घे सति सुपीर् इत्यवस्थायां तदनन्तरं खरवसानयोः विसर्जनीयः इत्यनेन विसर्गत्वे सति सुपीः इति रूपं तत्र सिद्धं भवति। सम्यक्। द्विवचने तत्र नाम मूलतः अत्र सकारान्तः एव शब्दः सुपिस् इति, यतोहि पिस् इति धातुः यः स्वीकृतः यस्मात् क्विब् विहितः सः सकारान्तः। पश्चात् तस्य ऋत्वं विसर्गत्वं वा क्वचित् दृश्यते, सः विषयः भिन्नः। अतः सुपिस् औ द्विवचने औ इति प्रत्ययः भवति प्रकृतनिमित्ताभावात्। तदेव ससजुषोरुः इति वा रोरुवधाया दीर्घ इति वा इत्यादीनि सूत्राणि नैव प्रवर्तन्ते। अतः सुपिस् औ सुपिसौ। सम्यक्। बहुवचने सुपिसा इति रूपं भवति। सम्यक्। तर्हि प्रथमा विभक्तिः सुपीः सुपिसौ सुपिसः। संबोधने हे सुपीः एवं खलु, हे सुपिसौ हे सुपिसः इत्येवं रूपाणि भवन्ति। समीचीनं। द्वितीयायां सुपिसं सुपिसौ सुपिसः। सम्यक्। तृतीयायां तत्र एकं रूपं दत्तं व्याख्यात्रा सुपिसा, द्विवचनस्यापि दत्तं सुपीर्भ्याम्। अत्र र्वोरुपधाया दीर्घिका नाम ससजुषोरुः र्वोरुपधाया दीर्घिका इत्येतेषां निमित्तानि सन्ति, अतः प्रवर्तन्ते। सम्यक्। अतः सुपिसा सुपीर्भ्यां सुपीर्भिः इति तृतीया। चतुर्थी सुपिसे सुपीर्भ्यां सुपीर्भ्यः पंचमी। सुपिसः सुपीर्भ्यां सुपीर्भ्यः षष्ठी। सुपिसः सुपिसोः सुपिसां सप्तमी। सप्तम्याः रूपद्वयं मूले प्रदत्तं वर्तते, पश्यन्तु। सुपीहिषु सुपीषु इत्येवं रीत्या। तद् सुपिस् सु इति भवति खलु। ससजुषोरुः सुपिरसु। ततः तदेव नाम ससजुषोरुः इति कृतं खलु, र्वोरुपधः दीर्घ इकः इति च सुपीर् सु एवं किल। ततः खरवसानयोर्विसर्जनीयः एवं किल। ततः तत्र वाशरि इत्यनेन विसर्जनीयस्य विसर्जनीयादेशः विकल्पेन एकस्मिन् पक्षे विसर्गो भवति, अपरस्मिन् पक्षे सकारः तत्र तिष्ठति। अतः सकारः यस्मिन् पक्षे भवति तस्मिन् पक्षे सुपी सु इत्यवस्थायां तत्र नुं विसर्जनीय षड्व्यवायेपि इति सूत्रं यत् पठितं, तेन सूत्रेण सकारस्य व्यवधाने सत्यपि प्रथमसकारस्य व्यवधाने सत्यपि परतः विद्यमानस्य सकारस्य षत्वं, तदनन्तरम् अस्य प्रथमसकारस्यापि ष्टुत्वेन तत्र षकारः इत्येवमेव किल पूर्वं पठितम्। अतः सुपी षु इति षकारद्वययुक्तं रूपं पक्षे वाशरि इत्यस्य प्रवृत्त्या विसर्गः तथैव श्रूयते सुपीः षु। अतः सुपीः षु सुपीषु इत्येवं रूपद्वयं सप्तमी बहुवचने लभ्यते इति भावः। समीचीनम्। अतः पूर्वं या प्रक्रिया पठिता पिपठीषु पिपठीः षु, सा प्रक्रिया अत्र अस्माभिः स्मर्तव्या।
सम्यक्। अग्रे तत्र कथयन् अस्ति व्याख्याता, एवं सुदूरिति। मूले उक्तं खलु एवं सुदूः इति। तत्र कः धातुः इति चेत् तुस् इति धातुः। मूले कथयन्नेव अस्ति तुसखण्डने इति, एवं किल। तुसखण्डने सु इति उपसर्गः तत्र ग्राह्यः, यथा पिस् इत्यत्र उपसर्गः गृहीतः पिसगत्यर्थके धातौ सति, एवमेव प्रकृतेपि तुस् इति धातुः ग्राह्यः। सम्यक्। नाम सु उपसर्गपूर्वकः तुस् धातुः ग्राह्यः, तस्मात् क्विप् प्रत्ययः कर्तव्यः, सुतुस् इति सिद्ध्यति। सर्वाणि अपि रूपाणि यथा सुपीः सुपिसु सुपिसः इत्यादीनि साधितानि, तद्वत् सुतुस् इत्यस्यापि सर्वाणि रूपाणि अत्र सिद्ध्यन्ति। कथं? तदेव सुतूः नाम तदेव सुतुस् सुप्रत्ययः, हलङ्याजनासोर्लोपः ससजुषोरुः रुवोरुपदः या दीर्घ इकः सुतूर्, एवं खलु। ऋत्वविसर्गे च सति नाम रेफस्य विसर्गे सति सुतूः इति रूपं तत्र सिद्धं भवति, एवं खलु। अतः सुतूः सुतुसौ सुतुसः संबोधने हे सुतूः हे सुतुसौ हे सुतुसः। द्वितीया सुतुसं सुतुसौ सुतुसः, तृतीया सुतुसा सुतूर्भ्यां, भ्यामादौ ऋत्वं रुवोर्वधः दीर्घैकः इति च स्मर्तव्यं। सुतुसा सुतूर्भ्यां सुतूर्भिः, सुतुसे सुतूर्भ्यां सुतूर्भ्यः पंचमी, सुतुसः सुतूर्भ्यां सुतूर्भ्यः षष्ठी, सुतुसः सुतुसोः सुतुसां सप्तमी, सुतुसि सुतुसोः सुतूषु इति विसर्गपक्षे, सुतूषुषु सुतूषुषु सुतूषु इति तदेव षत्वादि सन्दर्भे, नुं विसर्जनीय षड्व्यवायेऽपि इत्यादि प्रवृत्तिसन्दर्भे। नाम वाशरी इति इत्यस्य परिणामद्वारा रूपद्वयम् अत्र पूर्ववत् ज्ञेयम् इति भावः। समीचीनम्। अधुना तत्र अग्रे अग्रिमः सकारान्तः शब्दः अत्र चर्चनीयः वर्तते। तत्र व्याख्याता इङ्गितं करोति। विद्वान् इति वयं मूले द्रष्टुं शक्नुमः। तत्र उक्तं विद्वान् इति। तत्र कथं मूलतः अयं शब्दः सिद्धः भवति तद्विषये कथयन्नस्ति व्याख्याता। विदज्ञाने अदादिः, नाम विदज्ञाने इति धातुः एकः अदादिगणीयः, तस्मात् लट् इति प्रत्ययः विधीयते। केन? वर्तमाने लट् इति सूत्रेण। का स्थितिः लभ्यते? विद् लट्। कथयति? शत्रादेशः, नाम तस्य लटः स्थाने शत्रु इति आदेशः विधीयते। केन? लटश्शतृशानजावप्रथमा समानाधिकरणे। सम्यक्। का स्थितिः जायते? विद् शत्रु। अग्रे उच्यते विदेः शत्रुवसुः इति। एतेन सूत्रेण विद् धातोः परतः यः शत्रुप्रत्ययः वर्तते तस्य शत्रु इति प्रत्ययस्य स्थाने वसु इति आदेशः क्रियते। एवं किल? का स्थितिः जायते? विद् वस्, नाम वसु इत्यत्र उकारः यः वर्तते
सः तत्र इति संज्ञकः कथयति षित्वात् सार्वधातुकत्वात् शप् नाम वस्तुतः वसु इति आदेशादपि पूर्वं शत्रु इति प्रत्ययः यदा अस्माभिः विधीयते स च षित् वर्तते। अतः तिंशित् सार्वधातुकम् इत्यनेन तस्य सार्वधातुकत्वं वर्तते। अतः शप् इति विकरणप्रत्ययोऽपि मध्ये आगच्छति। तस्य च विषये किञ्चित् अस्माकं पूर्वज्ञानं स्यादेव इति विश्वसिमि। विस्तरेण तु अग्रे अस्माभिः पठिष्यते। सम्यक्। अतः किं कथयति सार्वधातुकत्वात् शप् नाम विद् शप् शत्रु शत्रु इत्यस्य वस इति आदेशः, परन्तु विद् इति धातुः अदादिगणीयः। अतः अदादिगणे यः शप् आगच्छति सः लुकं प्राप्नोति, सः न तिष्ठति इति भावः। अतः विद् वस् इत्येव तत्र स्थितिः लभ्यते। नाम तत्र अधिप्रभृतिभ्यः शपः इति एकं सूत्रमग्रे पठिष्यते, तेन शपः लुक् भवति। अत एव अयं गणः अदादिगणः लुग्विकरणः गणः इत्यपि उच्यते, इति नाम्नापि प्रसिद्धः वर्तते। सम्यक्। ततः सार्वधातुकमपि इति ङित्वान् लघुपदगुणः इति कथयति। नाम वस् इति अस्ति किल परतः, सः अपित् वर्तते। अपित् सार्वधातुकं ङिद्वद् भवति। नाम अयं वस् यः वर्तते तस्मिन् ङिद्वद् भावः आरोप्यते। इदं सूत्रं तिङन्ताधिकारे पठिष्यते। अपि च अत्र या कापि प्रक्रिया उच्यमाना वर्तते वर्तमाने लट् इति, सा तत्र कर्तृशप् इति अधिप्रभृतिभ्यः शपः इति च इत्येतत् सर्वमपि अस्माभिः तिङन्ताधिकारे पठिष्यते। कदाचित् भवतां प्राक्परिचयः तत्र स्यात्, यदि नास्ति तर्हि वयम् अत्र उक्तेन विवरणेन सामान्यतया परिचयम् अधुनैव प्राप्तुं शक्नुमः। विस्तरेण तु तिङन्ताधिकारे स्फुटीभविष्यति। सम्यक्। कथयति ङित्वान् लघुपदगुणः नाम वस् इत्यस्य ङित्वं विहितम्, अतः गुणः न भवति। कस्य स्थाने? विद् इत्यत्र यः वकारात् परतः विद्यमानः इकारः वर्तते, तस्य इकारस्य ए इति रूपेण गुणो न भवति इति भावः। एवं किल? अन्यथा वेदवस् इति भवति स्म। गुणः केन प्राप्तः भवति? गुणः तु प्रकृते पुगन्तलघुपदस्य च इत्यनेन प्राप्तः भवति। स चायं गुणः अत्र नापेक्षितः। अत एव तत्र ङीति च किं सूत्रं? ङीति च तच्च सूत्रमपि तिङन्ताधिकारे पठिष्यते, यच्च अष्टाध्याय्याः प्रथमे एव पादे पठ्यते। अतः लघुपदगुणः न भवति इति कृत्वा तत्र विद्वस् इति तथैव तिष्ठति। कथयति व्याख्याता कृदन्तत्वात् प्रातिपदिकत्वं। नाम कृतप्रत्ययः अत्र विहितः कः? लट् कृतप्रत्ययः वर्तते। सम्यक्। तद्विषये अपि अग्रे ज्ञास्यते। यतोहि धातोः अधिकारे तत्रापि कृताम् अधिकारे अयं लट् इति प्रत्ययः पठितो भवति। तर्हि तस्य स्थाने यः विहितः शत्रु इति आदेशः सोऽपि स्थानिपदभावेन कृदेव। तस्य स्थाने अपि विहितः यः वस् इति आदेशः सोऽपि स्थानिपदभावेन कृदेव। अतः कृदन्तत्वात् प्रातिपदिकत्वं भवति, प्रातिपदिकसंज्ञा तत्र भवति इति भावः। एवं किल? ततः विद्वस् शब्दः अत्र सिद्धो भवति। सम्यक्। अग्रे कथयति तस्मात् सुः नाम विद्वस् इति यः शब्दः वर्तते तस्मात् सुप्रत्ययो भवति। का स्थितिः लभ्यते? विद्वस् सु। कथयति उयित्वान् नुम् उगितजां सर्वनामस्थाने अधातोः इति खलु वदामः।
पठितमस्ति पूर्वं। विद्वस् इत्यत्र यः अन्त्यः अच् वर्तते तस्मात् परतः आगत्य तस्य अवयवत्वेन आगत्य नुम् तिष्ठति। नुमः न इति अवशिष्यते। का स्थितिः जायते? विद्वनससु, विद्वनससु कथयति। सान्तमहतः इति दीर्घः, एवं खलु? सान्तमहतः संयोगस्य इत्यनेन विद्वनस इत्यत्र नकारात् पूर्वं यः अकारः वर्तते तस्य दीर्घो भवति। का स्थितिः जायते? विद्वानससु अग्रे कथयति सुलोपः, सोर्लोपः भवति। विद्वानस सम्यक्। ततः कथयति सस्य संयोगान्तलोपः। विद्वान् इत्येव तत्र अवशिष्यते। विद्वान् कथयति तस्य असिद्धत्वात् न लोपो नेति भावः। नाम संयोगान्तलोपस्य असिद्धत्वात् प्रकृते न लोपः प्रातिपदिकान्तस्य इति न प्रवर्तते। नाम न लोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ संयोगान्तस्य लोपः इति असिद्धः। अतः तद्दृष्टौ अत्र अन्ते नकारः नास्ति, सकारः अस्ति। सकारः एव अस्ति, अतः नकारस्य लोपं कर्तुं न लोपः प्रातिपदिकान्तस्य इति न प्रभवति। अतः विद्वान् इति रूपं तत्र सिद्धं भवति। एवं खलु? इति विशेषः। अग्रे कथयति सान्तत्वाभावात् वसुस्रंसु ध्वन्स्वनुडुहान्तः पूर्वं सूत्रं पठितं खलु। तेन प्रकृते दत्त्वन्न इति, नाम वस् इत्यस्य सकारस्य दत्त्वं विधीयते खलु वानवः। तेन किमुच्यते इति चेत् तत्र सान्तवस्वन्तस्य इत्येवं किल उक्तं। तत्र स्रंस्वादेश्च दः स्यात् पदान्ते, सान्तत्वमपेक्षितं। सान्तत्वमेव नास्ति तर्हि तत्र सान्तत्वाभावात् तेषां दत्त्वमपि न भवितुम् अर्हति इति। प्रकृते सान्तत्वं न लभ्यमानं वर्तते विद्वस् इति शब्दस्य, अथवा वस्सु इत्यस्मात् लब्धः यः वस् इति तस्य। अयं विचारः अस्माभिः पूर्वं पठितः वर्तते। अस्मिन्नेव शब्दे तस्य सान्तत्वमपि लप्स्यते, विद्वस् शब्दे एव। यत्र लप्स्यते तत्र दत्त्वं भविष्यति विद्वद्भ्याम् इत्यादिषु। सम्यक्। अतः वसुस्रंसु ध्वंसुर्णुहान्तः इति यत् सूत्रं पूर्वं पठितं तत् किञ्चिदत्र स्मरामः। अग्रिमेषु रूपेषु तत्र सरलता भविष्यति प्रक्रियायाः तत्र प्रतिपादनवेलायाम्। अस्तु, अग्रे कथयति विद्वांसौ इति, नाम द्विवचने तत्र विद्वांसौ इति रूपं भवति। मूले रूपं प्रदत्तं वर्तते खलु। विद्वांसौ विद्वांसः इति कथयति सुटि नुमि, नाम विद्वस् शब्दात् सुटि, सुटि अर्थात् औजस् अम् औट् एतेषु प्रत्ययेषु परतः। सुप्रत्यये परतः तु साधितं। सम्यक्। कथयति नुमि विद्वनस् औ जस् अम् औट् एतेपि अत्र स्मर्तव्याः। कथयति सान्तमहतः इति दीर्घः विद्वानस औ अथवा जस् अथवा अम् अथवा औट्। कथयति नश्चापदान्तस्य इति अनुस्वारः इति भावान्। नश्चापदान्तस्य जलित्यनेन अनुस्वारो भवति। विद्वानस औ इत्यवस्थायां नकारस्य अनुस्वारः विद्वांस औ विद्वांसौ। सम्यक्। तर्हि जसि परतः विद्वांसस् सस्य रुत्वे विसर्गे सति विद्वांसः इति रूपम्। एवं किल। द्वितीयाविभक्तेः एकवचने विद्वांसम् इति भवति। अत्र
आं साधितं, परन्तु सम्बोधनं नोक्तं खलु. सम्बोधनं कथं? हे विद्वन्, हे विद्वांसौ, हे विद्वांसः. द्वितीया आं, परन्तु सम्बोधनं प्रति अधुनैव खलु आगन्तव्यं. प्रथमा साधिता अस्ति एतावता अस्माभिः. तर्हि प्रथमा विद्वान्, विद्वांसौ, विद्वांसः. सम्बोधनप्रथमा हे विद्वन्, हे विद्वांसौ, हे विद्वांसः. द्वितीया विभक्तेः एकवचने विद्वांसं, विद्वांसौ, बहुवचने तु रूपं द्रष्टव्यं वर्तते अत्र. तत्र विशेषः अस्ति. आं, तर्हि कथयति नश्चेति अनुस्वारः इति भावः. तर्हि सुटिपरतः अस्माभिः सम्बोधनसहितानि रूपाणि अत्र दृष्टानि. एवं किल. सम्बोधने तदेव नाम तत्र सान्तमहतस्संयोगस्य इति दीर्घः न प्रवर्तते, तावान् विशेषः. अस्तु, अग्रे कथयति व्याख्याता शसादावचिविशेषमाह इति. नाम शस् इत्यादिषु प्रत्ययेषु परतः तत्रापि अजादयः सन्ति प्रत्ययाः ये परतः, तत्र विशेषं कथयति. तत्र स्थितिः भवति विद्वस् अस्. अस् अर्थात् शसः अस् इति अवशिष्यते. तत्र विद्वस् अस्, विद्वस् अस् इत्यवस्थायां तत्र सूत्रमुच्यते. अग्रे सूत्रं च वर्तते एवं. वसोः सम्प्रसारणम् इति. षष्ठम् इदं सूत्रं भवति. षष्ठाध्यायस्य चतुर्थपादस्य 31अधिकशततमं सूत्रमिदं भवति. सम्यक्. अत्र वसोः इति एकं पदं भवति. वसु इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तं भवति. सम्प्रसारणम् इति तत्र प्रथमान्तं पदं भवति. प्रकृते भस्य अङ्गस्य इत्यनयोः अधिकारः वर्तते इति वक्ष्यते अग्रे. व्याख्याता कथयति प्रत्ययग्रहणपरिभाषया वसोः इति तदन्तग्रहणं. प्रत्ययग्रहणे तदन्ताः ग्राह्याः. वसोः सम्प्रसारणम् इत्यत्र विदेः शत्रुवसुः इति शत्रुप्रत्ययस्य स्थाने तत्र वसु इति यः विहितः सः प्रत्यय एव. अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति अत्र भवति. यद्यपि मूलतस्तु अत्र प्रत्ययः लट्, तस्य स्थाने शत्रु, तस्य स्थाने च वसु इति विहितः. अतः परम्परया अस्य वसु इत्येतस्यापि प्रत्ययत्वम् अस्त्येव इति भावः. सम्यक्. कथयति वसोरिति तदन्तग्रहणं, नाम तदन्तस्य ग्रहणमत्र क्रियते. कथयति भस्य इत्यधिकृतं. नाम इतः पूर्वं भस्य इति अधिकारो भवति आरब्धः, सः अत्र स्वीक्रियते. अङ्गस्य इत्यपि, नाम अङ्गाधिकारे अपि इदं वर्तते, तदपि न विस्मर्तव्यम्. अस्तु, यतोहि वयं जानीमः षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रमेव अङ्गस्य इति वर्तते. सम्यक्. कथयति तदाह वस्वन्तस्येति. सूत्रार्थः द्रष्टव्यः. वस्वन्तस्य भस्य सम्प्रसारणं स्यात् इत्युच्यते. एवं खलु. नाम वस्वन्तं यद्वर्तते तस्य सम्प्रसारणं भवति, परन्तु भत्वं तस्य अपेक्षितं. तस्य नाम कस्य? वस्वन्तं यद्वर्तते तस्य वस्वन्तस्य भत्वम् अपेक्षितं वर्तते. तस्य भसंज्ञा अपेक्षिता भवति. तादृशस्य भसंज्ञकस्य तत्र सम्प्रसारणं भवति इति भावः. सम्प्रसारणं च वयं जानीमः
यत् यणः इक् इति आदेशः यः भवति सः सम्प्रसारणम् इत्युच्यते। सम्यक् कथयति। शसि वकारस्य उत्त्वेन स्थितिः का वर्तते? विद्वस् अस् इति स्थितिः वर्तते। भसंज्ञा अपि अस्ति। केन? यचिभं। कस्य? विद्वस् इत्येतस्य। कथयति। वकारस्य उत्त्वे विदु अस् इति स्थिते। एवं खलु? नाम विद्वस् अस् इति खलु स्थितिः वर्तते। विद्वस् इत्यवस्थायां वकारस्य उ इति आगतं। विद् उ अस् विदु अस् इति लभ्यते इति भावः। विदु अस् अस् नाम द्वितीयः अस् नाम शसः अस् अपि स्वीकर्तव्यः। कथयति। विदु अस् अस् नाम वयम् अस् अपि योजयामः अत्र स्पष्टतार्थं। व्याख्यात्रा तु विदु अस् इत्येव उक्तं लाघवेन। अतः वयम् अत्र विदु अस् अस् इति स्थिते कथयति। सम्प्रसारणाच्च इति पूर्वरूपे नाम विदु अस् इत्यत्र उकारः यः सम्प्रसारणद्वारा लब्धः तस्माच्च परतः विद्यते यः अकारः तयोरनयोः उभयोः अपि स्थाने पूर्वरूपं भवति। नाम उकाराकारयोः स्थाने उकारः एव भवति। उकारः इत्येव आदेशः भवति। अतः विदु अस् नैव सम्प्रसारणे सति विदु अस् विदु स विदु स इति स्थितिः खलु लब्धा अधुना। नाम उकारः यः वर्तते अकारः यः वर्तते अनयोः उकाराकारयोः स्थाने उकारः इत्येव आदेशो भवति इति भावः। अतः तत्र विदुस् इति लब्धं। विदुस् अस् इति स्थितिः लब्धः। नाम अस् नाम शसः अस्। तदेव कथयन्नस्ति। सम्प्रसारणाच्च इति पूर्वरूपे विदुस् इति स्थिते नाम विदुस् इति स्थितिः लब्धः। विदुस् अस् इति स्थितिः लब्धः वस्तुतः। कथयति। प्रत्ययावयवत्वात् सस्य षत्वम् इत्यर्थः। नाम वस् यः अस्ति सोऽपि प्रत्ययावयवः। नाम वस् इत्यत्र यः वर्तते सकारः सः अपि प्रत्ययावयवः एव खलु। लटः शत्रुविहितः शतुः च स्थाने वसु इति आदेशः विहितः। अतः अत्र विद्यमानः सकारः प्रत्ययावयवभूत एव। अतः तस्य षत्वम् आदेशप्रत्ययोः इत्यनेन किमायातं। विदुष अस् मेलनेन विदुषस् विदुष अस् विदुषस् इति आयातं खलु। विदुषस् इति लब्धं। ततः सकारस्य रुत्वं विसर्गश्च विदुषः इति रूपं तत्र भवति सिद्धं। सम्यक् अग्रे कथयति। षत्वतुकोरसिद्धः इति पूर्वरूपस्य असिद्धत्वं न शङ्क्यं। तत्र सूत्रं किञ्चन वर्तते। षत्वतुकोरसिद्धः तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते इति चिन्तयामि। अग्रे पठिष्यते। कः तस्य अर्थः? षत्वे तुकी च कर्तव्ये एकादेशशास्त्रम् असिद्धं स्यात् इत्युच्यते। कः असिचत् अधीत्य प्रेत्य इत्यादीनि रूपाणि तत्र साधयिष्यन्ते। अस्य सूत्रस्य यदि सामान्यतया अर्थम् अधुना वयं पश्यामः बुद्धौ स्थापयामः तर्हि अत्र किं कथयितुमिष्यते इति स्पष्टीभवितुमर्हति। अथवा अधुनैव षत्वतुकोरसिद्धः इति सूत्रं यद् वर्तते तत्र गत्वा एतत् पुटसङ्ख्या नाम एतत् पृष्ठसङ्ख्या लेखनीया। तत्र पादटिप्पणी च लेखनीया यद् मया एतत् सूत्रावगमनानन्तरं वसोः सम्प्रसारणम् इत्यत्र कृतं विचारं पुनः नाम तत्रत्यं विचारं द्रक्ष्यामि। तत्र च या पङ्क्तिः आयाता ताम् अवगमिष्यामि। यदि अधुनैव सामान्यतया तस्य सूत्रस्य परिचयम् अर्थम् अवगन्तुं यत्नं कुर्मः तर्हि एषा पङ्क्तिः अत्रैव अवगन्तुं शक्या। कथ्यते षत्वतुकोरसिद्धः इति पूर्वरूपस्य असिद्धत्वं न शङ्क्यम्। अत्र पूर्वरूपमेव न भवति, तस्य असिद्धत्वं भवति षत्वतुकोरसिद्धः इत्यनेन।
कथयति नाम प्रकृतिषत्वं विहितं वर्तते खलु केन आदेशप्रत्ययोः अत एव विदुषः इति रूपं सिद्धं परन्तु तत्र उच्यते पूर्वरूपमेव न जातं तर्हि इणः परतः न लभ्यते कः सकारः यतोहि अकारः तत्र व्यवधानीभूतः मध्ये भविष्यति परन्तु तद् असिद्धत्वम् अत्र न शङ्क्यं कुतः कथयति पदान्तपदाद्योः एकादेशे एव तत्प्रवृत्तेः नाम पदस्य अन्ते अथवा पदस्य आदौ यदि एकादेशः कृतः भवति तत्रैव षत्पतुकोरसिद्धः इति प्रवर्तते नान्यत्र प्रकृते तु भत्वात् पदान्तत्वं नास्ति प्रकृते तु भसौन्यायः पदसंज्ञायाः बाधः कृतः वर्तते अतः षत्पतुकोरसिद्धः इत्यस्य अत्र अवसर एव नास्ति इति भावः सम्यक् एवञ्च विदुषः द्वितीयाविभक्तिं यावत् अस्य शब्दस्य रूपाणि अत्र सिद्धानि अन्यानि अपि रूपाणि अग्रिमे पाठे अस्माभिः साधयिष्यन्ते अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 75तमः पाठः एषः सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः तत्र भवद्भ्यः